श्रीगोवर्धनाष्टकम्। श्रीगोवर्धनाय नमः। नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधदघरिपुर्लब्धसप्ताहवासः। धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः। पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि। यस्तं जम्बुदविषमकुरुत स्तम्भसम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः। आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत तुष्टिविस्फारदृष्टिः। यस्मै कृष्णः स्वयमरयसद् वल्लवैर्दत्तमन्नं धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः। अद्यापूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीड्यढाढ्यः। षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः। श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशे रस्वनं सञ्चरद्भिः। अम्भः शोधप्रहरिककुले नाकुले नानुयातैर्वातैर्जुष्टैः प्रथयतु सदा शर्म गोवर्धनो नः। कंसारातेस्तरिविलसितैरातरानङ्गरङ्गे राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्थ्यसिन्धोर्व्रीचिव्रातैः प्रथयतु सदा शर्म गोवर्धनो नः। यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद व्रजमृगदृशा परममाणाद्विग्रहस्य। खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः। गान्धर्वायः सुरतकलहोद्यामतावावदूके क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसे कुञ्जैस्तल्पोपरि परिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः। यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः सुष्ठु गोवर्धनस्य। सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं। श्री अन्नपूर्णा स्तोत्र मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डित वेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम्। केयूरहाटकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्युकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम्। आलीकदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये
भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् गंधर्व देव ऋषि नारद कौशिकात्रि व्यासाम्बरीश सकलोद्भव काश्यपाद्या भक्त्या स्तुवन्ति निगमागमसूत्र मंत्रे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादि कर्म रचना भवदीय चेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थलनिकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् सद्भक्तकल्पलतिके भुवने कवन्द्ये भूतेश हृतकमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् अम्ब त्वदीय चरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजनः प्रथितोन्न कामाः प्रीता महेश वनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधद घरिपुर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुद विषमकुरुत स्तम्भसम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरयसद् वल्लभैर्दत्तमन्नम् धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः अद्यापूर्ज प्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीड्य ढाढ्यः षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नम् हृत्वा शङ्कोत्कर परवशे रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयातेर्वातैर्जुष्टैः प्रथयतु सदा शर्म गोवर्धनो नः कंसारातेस्तरिविलसितैरातरानङ्गरङ्गे
राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्त्यसिन्धोर्व्रीचिव्रातेः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद व्रजमृगदृशा परममाणाद्विग्रहस्य खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतकलहोद्यामतावावदूके क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसे कुञ्जैस्तल्पोपरि परिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं श्री अन्नपूर्णा स्तोत्र मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डित वेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यं केयूरहाटकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्युकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् आलीकदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् गन्धर्वदेव ऋषि नारद कौशिकात्री व्यासाम्बरीश सकलोद्भव काश्यपाद्या भक्त्या स्तुवन्ति निगमागमसूत्रमन्त्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादिकर्म रचना भवदीय चेष्टा तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे शुदिताय मह्यं शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थलनिकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सद्भक्तकल्पलतिके भुवने कवन्द्ये भूतेश हृतकमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् अम्ब त्वदीय चरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य
प्राणेश्वरी प्रणत भक्त जनाय शीघ्रं कामाक्षि रक्षित जगत्त्रितये न पूर्णे भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजनः प्रथितो न कामाः प्रीता महेश वनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधदघरिपुर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुत स्तम्भसम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरयसद् वल्लवैर्दत्तमन्नम् धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः अद्यापूर्ज प्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीड्य ढाढ्यः षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्कर परवशे रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयातेर्वातैर्जुष्टेः प्रथयतु सदा शर्म गोवर्धनो नः कंसारातेस्तरिविलसितैरातरानङ्गरङ्गे राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्त्यसिन्धोर्व्रीचिव्रातेः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद् व्रजमृगदृशा परममाणाद्विग्रहस्य खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतकलहोद्यामतावावदूके क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसे कुञ्जैस्तल्पोपरि परिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं श्री अन्नपूर्णा स्तोत्र मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डित वेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजेषुदिताय मह्यम् केयूरहाटकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्युकुले दुग्ध
शुद्धान्न पात्रवर कांचन दर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् आली कदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् गंधर्व देव ऋषि नारद कौशिकात्री व्यासाम्बरीश सकलोद्भव काश्यपाद्या भक्त्या स्तुवन्ति निगमागम सूत्र मंत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादि कर्म रचना भवदीय चेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् संध्यात्रये सकल भूसुर सेव्यमाने स्वाहा स्वधामि पितृदेव गणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सद्भक्त कल्पलतिके भुवने कवन्द्ये भूतेश हृत कमल मग्न कुचाग्र भृंगे कारुण्यपूर्ण नयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् अम्ब त्वदीय चरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणत भक्तजनाय शीघ्रं कामाक्षि रक्षित जगत्त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजनः प्रथितो न कामाः प्रीता महेश वनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधद घरिपुर्लब्ध सप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुद विषमकुरुत स्तम्भ संभेद शून्यं स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरयसद् वल्लभैर्दत्तमन्नं धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः अद्यापूर्ज प्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभि सैरिभिः क्रीड्य ढाढ्यः षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयित सरसि
पद्मसौरभ्यरत्नम् हृत्वा शङ्कोत्कर परवशे रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयातेर्वातेर्जुष्टेः प्रथयतु सदा शर्म गोवर्धनो नः कंसारातेस्तरिविलसितेरातरानङ्गरङ्गे राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्त्यसिन्धोर्व्रीचिव्रातेः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद व्रजमृगदृशा परममाणाद्विग्रहस्य खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतकलहोद्यामतावावदूकेः क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसे कुञ्जैस्तल्पोपरि परिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं श्री अन्नपूर्णास्तोत्र मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यं केयूरहाटकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्युकोले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् आलीकदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् गन्धर्व देव ऋषि नारद कौशिकात्री व्यासाम्बरीश सकलोद्भव काश्यपाद्या भक्त्या स्तुवन्ति निगमागमसूत्रमन्त्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादिकर्म रचना भवदीय चेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे शुदिताय मह्यं शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थलनिकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सद्भक्तकल्पलतिके भुवने कवन्द्ये भूतेश हृतकमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्ण नयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् अम्बत्
त्वदीय चरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षि रक्षित जगत्त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रथितो न कामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधद घरिपुर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुद विषमकुरुत स्तम्भ सम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरयसद् वल्लवैर्दत्तमन्नं धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः अद्यापूर्ज प्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभि सैरिभिः क्रीड्य ढाढ्यः षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्कर परवशे रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयातेर्वातैर्जुष्टैः प्रथयतु सदा शर्म गोवर्धनो नः कंसारातेस्तरिविलसितैरातरानङ्गरङ्गे राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्थ्यसिन्धोर्व्रीचिव्रातैः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद व्रजमृगदृशा परममाणाद्विग्रहस्य खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतकलहोद्यामतावावदूकेः क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसेः कुञ्जैस्तल्पोपरिपरिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं श्री अन्नपूर्णास्तोत्र मंदारकल्पहरिचन्दन पारिजात
मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् केयूरहाटकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्युकोले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवि त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् गन्धर्वदेवऋषिनारदकौशिकात्री व्यासाम्बरीश सकलोद्भवकाश्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूत्रमन्त्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादिकर्म रचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थलनिकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सद्भक्तकल्पलतिके भुवने कवन्द्ये भूतेश हृतकमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् अम्ब त्वदीयचरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रथितो न कामाः प्रीता महेश वनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधद घरिपुर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुत स्तम्भसम्भेदशून्यम् स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरयसद् वल्लवैर्दत्तमन्नम् धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः
अद्यापूर्ज प्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभि सैरिभि क्रीड्य ढाढ्यः षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नम् हृत्वा शङ्कोत्कर परवशे रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयातेर्वातेर्जुष्टेः प्रथयतु सदा शर्म गोवर्धनो नः कंसारातेस्तरिविलसितेरातरानङ्गरङ्गे राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्त्यसिन्धोर्व्रीचिव्रातेः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद व्रजमृगदृशा परममाणाद्विग्रहस्य खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतकलहोद्यामतावावदूके क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसे कुञ्जैस्तल्पोपरि परिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं श्री अन्नपूर्णा स्तोत्र मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डित वेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् केयूरहाटकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्युकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् आलीकदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् गन्धर्वदेव ऋषि नारद कौशिकात्रि व्यासाम्बरीश सकलोद्भव काश्यपाद्या भक्त्या स्तुवन्ति निगमागमसूत्रमन्त्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादिकर्म रचना भवदीय चेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थलनिकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः
भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् सद्भक्तकल्पलतिके भुवने कवन्द्ये भूतेश हृतकमलमग्नकुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् अम्ब त्वदीय चरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षितजगत्त्रितयेन्नपूर्णे भिक्षां प्रदेहि गिरिजेषु दिताय मह्यम् भक्त्या पठन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रथितोऽन्न कामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दधदघरिपुर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रेयान् प्रथयतु सदा शर्म गोवर्धनो नः पीतो यस्मादपरिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुत स्तम्भसम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोमपङ्कं स्तवीयः शैलोऽस्मीति स्फुटमभिदधत तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरयसद् वल्लभैर्दत्तमन्नम् धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः अद्यापूर्ज प्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीड्य ढाढ्यः षष्पालम्बोत्तमटयायः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नम् हृत्वा शङ्कोत्कर परवशे रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयातेर्वातेर्जुष्टेः प्रथयतु सदा शर्म गोवर्धनो नः कंसाराते स्तरिविलसितैरातरानङ्गरङ्गे राभीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्याः धौतग्रावावलिरमलिनेर्मानसामर्थ्यसिन्धोर्व्रीचिव्रातेः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिनामाददे चक्रवर्ती शुल्कं नान्यद व्रजमृगदृशा परममाणाद्विग्रहस्य खट्टस्योच्चैर्मधुकररुचिरस्तस्य धाम प्रपञ्चे श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतकलहोद्यामतावावदूके क्लान्तस्रोत्रोत्पलवलीभिः क्षिप्तपिञ्छावतंसे कुञ्जैस्तल्पोपरि परिलुठ वैजयन्ती परीते पुण्याङ्गश्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर मेध्यः पद्याष्टकमलचटुलः
सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनपदद्वन्द्व शोणारविन्दे विन्दन प्रोमोत्करमिह करोत्यद्रिराजे सवासं श्री अन्नपूर्णा स्तोत्र मंदार कल्पहर चंदन पारिजात मध्ये शशांक मणिमंडित वेद संस्थे अर्धेन्दु मौलि सुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यं केयूरहाट कटांगद कर्णपूरे कांची कलाप मणिकांतल सद्युकूले दुग्धान्न पात्रवर कांचन दर्विहस्ते भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् आली कदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् गंधर्व देव ऋषि नारद कौशिकात्रि व्यासाम्बरीश सकलोद्भव काश्यपाद्या भक्त्या स्तुवन्ति निगमागम सूत्र मंत्रे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिदेवः सृष्ट्यादि कर्म रचना भवदीय चेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्य दुःख भयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् संध्यात्रये सकल भूसुर सेव्यमाने स्वाहा स्वधामि पितृदेव गणार्तिहन्त्री जायः सुताः परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् सद्भक्त कल्पलतिके भुवने कवन्द्ये भूतेश हृत कमल मग्न कुचाग्र भृंगे कारुण्यपूर्ण नयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् अम्ब त्वदीय चरणाम्बुज संश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि परारविन्द भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणत भक्तजनाय शीघ्रं कामाक्षि रक्षित जगत्त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजे शुदिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजनः प्रथितोऽन्न कामाः प्रीता महेश वनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि।